ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 22 श्लोका 11। स्वकिङ्कर आवेदन शङ्कितः यमः शङ्कितो यमः स्वकिङ्करावेदन शङ्कितो यमः त्वत् अङ्घ्रिभक्तेषु त्वदङ्घ्रिभक्तेषु न गम्यताम् इति त्वदङ्घ्रिभक्तेषु न गम्यताम् इति स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यताम् इति स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यताम् इति स्वकीयभृत्यान् अशिशिक्षत् उच्चकैः स देव वातालयानाथ पाहि मां स देव वातालयानाथ पाहि मां स्वकीयभृत्यानशिशिक्षदुच्चकैः सदेव वातालयानाथ पाहि मां स्वकीयभृत्यानशिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि मां स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यानशिशिक्षदुच्चकैः सदेव वातालयानाथ पाहि मां स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यानशिशिक्षदुच्चकैः सदेव वातालयानाथ पाहि मां स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यानशिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि मां स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यानशिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम्।